అందరికీ నమస్కారం. శ్రీమాత్రే నమః. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. 108 దీపలక్ష్మి దేవతల స్తోత్రము 15వ స్తోత్రము. ఓం హ్రీం శ్రీం హీం హిరణ్యలక్ష్మీ దేవ్యే నమః. हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णस्वरूपिणी. श्रियं देहि धनं देहि हिरण्यं देहि मे सदा. ॐ ह्रीं श्रीं हीं हिरण्यलक्ष्मी देव्ये नमः. हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णस्वरूपिणी. श्रियं देहि धनं देहि हिरण्यं देहि मे सदा. ॐ ह्रीं श्रीं हीं हिरण्यलक्ष्मी देव्ये नमः. हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णस्वरूपिणी. श्रियं देहि धनं देहि हिरण्यं देहि मे सदा. ॐ ह्रीं श्रीं हीं हिरण्यलक्ष्मी देव्ये नमः. हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णस्वरूपिणी. श्रियं देहि धनं देहि हिरण्यं देहि मे सदा. ॐ ह्रीं श्रीं हीं हिरण्यलक्ष्मी देव्ये नमः. हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णस्वरूपिणी. श्रियं देहि धनं देहि हिरण्यं देहि मे सदा. ॐ ह्रीं श्रीं हीं हिरण्यलक्ष्मी देव्ये नमः. हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णस्वरूपिणी. श्रियं देहि धनं देहि हिरण्यं देहि मे सदा. ॐ ह्रीं श्रीं हीं हिरण्यलक्ष्मी देव्ये नमः. हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णस्वरूपिणी. श्रियं देहि धनं देहि हिरण्यं देहि मे सदा. ॐ ह्रीं श्रीं हीं हिरण्यलक्ष्मी देव्ये नमः. हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णस्वरूपिणी. श्रियं देहि धनं देहि हिरण्यं देहि मे सदा. ॐ ह्रीं श्रीं हीं हिरण्यलक्ष्मी देव्ये नमः. हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णस्वरूपिणी. श्रियं देहि धनं देहि हिरण्यं देहि मे सदा. ॐ ह्रीं श्रीं हीं हिरण्यलक्ष्मी देव्ये नमः. हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णस्वरूपिणी. श्रियं देहि धनं देहि हिरण्यं देहि मे सदा. ॐ ह्रीं श्रीं हीं हिरण्यलक्ष्मी देव्ये नमः. हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णस्वरूपिणी. श्रियं देहि धनं देहि हिरण्यं देहि मे सदा. ॐ ह्रीं श्रीं हीं हिरण्यलक्ष्मी देव्ये नमः.
हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णास्वरूपिणी श्रियं देहि धनं देहि हिरण्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं हिरण्यलक्ष्मी देव्ये नमः। हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णास्वरूपिणी श्रियं देहि धनं देहि हिरण्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं हिरण्यलक्ष्मी देव्ये नमः। हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णास्वरूपिणी श्रियं देहि धनं देहि हिरण्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं हिरण्यलक्ष्मी देव्ये नमः। हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णास्वरूपिणी श्रियं देहि धनं देहि हिरण्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं हिरण्यलक्ष्मी देव्ये नमः। हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णास्वरूपिणी श्रियं देहि धनं देहि हिरण्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं हिरण्यलक्ष्मी देव्ये नमः। हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णास्वरूपिणी श्रियं देहि धनं देहि हिरण्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं हिरण्यलक्ष्मी देव्ये नमः। हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णास्वरूपिणी श्रियं देहि धनं देहि हिरण्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं हिरण्यलक्ष्मी देव्ये नमः। हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णास्वरूपिणी श्रियं देहि धनं देहि हिरण्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं हिरण्यलक्ष्मी देव्ये नमः। हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णास्वरूपिणी श्रियं देहि धनं देहि हिरण्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं हिरण्यलक्ष्मी देव्ये नमः। हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णास्वरूपिणी श्रियं देहि धनं देहि हिरण्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं हिरण्यलक्ष्मी देव्ये नमः। हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णास्वरूपिणी श्रियं देहि धनं देहि हिरण्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं हिरण्यलक्ष्मी देव्ये नमः। हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णास्वरूपिणी श्रियं देहि धनं देहि हिरण्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं हिरण्यलक्ष्मी देव्ये नमः।
हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णास्वरूपिणी श्रियं देहि धनं देहि हिरण्यं देहि मे सदा। ॐ ह्रीं श्रीं ह्रीं हिरण्यलक्ष्मी देव्ये नमः। हेमलक्ष्मी नमस्तुभ्यं स्वर्णवर्णास्वरूपिणी श्रियं देहि धनं देहि हिरण्यं देहि मे सदा।